श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं द्वादशाधिकशततमः सर्गः। ते रावणवधं दृष्ट्वा देवगन्धर्वदानवाः जग्मुस्वैस्वैर्विमानैस्ते कथयन्तः शुभाः कथाः। रावणस्य वधं घोरं राघवस्य पराक्रमं सुयुद्धं वानराणां च सुग्रीवस्य च मन्त्रितम्। अनुरागं च वीर्यं च मारुतेर्लक्ष्मणस्य च पतिव्रता त्वं सीताया हनुमति पराक्रमं। कथयन्तो महाभागा जग्मुर्हृष्टा यथा गतं राघवस्तु रथं दिव्यं इन्द्रदत्तं शिखिप्रभम्। अनुज्ञाप्य महाबाहुः मातलिं प्रत्यपूजयत् राघवेणाभ्यनुज्ञातो मातलिक्षकसार शक्रसारथिः। दिव्यं तं रथमास्थाय देवमेवोत्पपातः तस्मिन् स्तुतिवमारूढे सरथे रतिनां वरः। राघवः परमप्रीतः सुग्रीवं परिषस्वजे परिष्वज्यतु परिष्वज्य च सुग्रीवं लक्ष्मणेन वादितः। पूज्यमानो हरिगणैः आजगाम बलालयम् अथोवाच स काकुत्स्थः समीपपरिवर्तिनम्। सौमित्रिं मित्रसम्पन्नं लक्ष्मणं शुभलक्षणं विभीषणमिमं सौम्य लङ्कायामभिषेचय अभिषेचय। अनुरक्तं च भक्तं च तथा पूर्वोपकारिणं एष मे परमकामो यदियं रावणानुजं। लङ्कायां सौम्य पश्येयम् अभिषिक्तं विभीषणम्। एवमुक्तस्तु सौमित्री राघवेण महात्मना। तथेत्युक्त्वा सुसंहृष्टः सौवर्णं घटमादते तं घटं वानरेन्द्राणां हस्ते दत्त्वा मनोजवान्। व्याधिदेश महासत्त्वः समुद्रसलिलं तदा अतिशीघ्रं ततो गत्वा वानरास्ते मनोजवाः। आगतास्तु जलं गृह्य समुद्रादानरोत्तमाः ततस्त्वेकं घटं गृह्य संस्थाप्य परत्मासने। घटेन तेन सौमित्रीरभ्यषिच्छ अभ्यषिच्छत् विभीषणं। लङ्कायां रक्षसायां मध्ये राजानं रामशासनात् विधिना मन्त्रदृष्टेन सुहृद्गण समावृतः। अभ्यषिच्छस्तदा सर्वे राक्षसा वानरास्तथा प्रहर्षं मतुलं गत्वा तुष्टुवु राममेव हि तस्यामात्या जहृषिरे भक्ता येच्छास्य राक्षसाः। दृष्टा विषिक्तं लङ्कायां राक्षसेन्द्रं विभीषणं राघवः परमां प्रीतिं जगाम सह लक्ष्मणः। सतद्राज्यं महत्प्राप्य रामदत्तं विभीषणः सान्त्वयित्वा प्रकृतस्ततो राममुपागमत् सान्त्वयित्वा प्रकृत ततो राममुपागमन् दध्यक्षतान् मोदकान् शलाजा सुमनसस्थताम्। आजपुरत संहृष्टा पौरास्तस्मै निशाचराः सहतान् गृहीत्वा दुर्धर्षो राघवाय निवेदयत्। माङ्गल्यं मङ्गलं सर्वं लक्ष्मणाय च वीर्यवान् कृतकाय समृद्धार्थं दृष्ट्वा रामो विभीषणं प्रतिजग्राह तत्सर्वं तस्यैव प्रतिकाम्यया। तत शैलोपमं वीरं प्राञ्जलिं प्रणतं स्थितम् उवाचेदं वचो रामो हनुमन्तं प्लवङ्गमम्। अनुज्ञाप्य महाराजं इमं सौम्य विभीषणं गच्छ सौम्यपुरीं लङ्काम् अनुज्ञाप्य यथाविधि प्रविश्य नगरीं लङ्कां कौशलं ब्रूहि मैथिलीं। वेदेह्या मां च कुशलं सुग्रीवं च स लक्ष्मणम्
आचक्ष्व वदतां श्रेष्ठ रावणं च हतं व्रणे प्रियमेतद्धि इहक्याहि वैदेह्यास्त्वं हरीश्वर प्रतिगृह्यतु सन्देशम् उपावर्तितुमर्हसि। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे द्वादशाधिक शततमः सर्गः।